मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। गतपाठे अस्माभिः गतिकारकोपपदानां कृद्भिः सह समासवचनं प्राक् सुबुत्पत्तेः इति परिभाषा पठिता। तत्र च गतिसंज्ञकस्य कृदन्तेन सह समासस्य उदाहरणं सुबुत्पत्तेः प्रागेव भवति इत्यस्य उदाहरणं दृष्टं व्याघ्री। अपि च कारकस्य कृदन्तेन सह समासस्य उदाहरणं सुबुत्पत्तेः पूर्वमेव समासस्य उदाहरणम् अश्वक्रीति। एवमेव उपपदसंज्ञकस्य कृदन्तेन सह समासस्य उदाहरणं कच्छति इति दृष्टम्। एषु त्रिषु अपि उदाहरणेषु तत्र सुबुत्पत्तेः प्रागेव समासः कृतः। त्रिषु अपि उदाहरणेषु यदि सुबुत्पत्तिं विधाय समासः उच्येत तर्हि सुबुत्पत्त्याः प्राक् स्त्रीप्रत्ययेन भाव्यम्। तर्हि समासात् पूर्वं तत्र टापः प्रसक्त्या अदन्तत्वाभावात् नीषादीनां प्रसक्तिः न भवति। तावन्तमेव लभ्यते, अपेक्षितं तु नीषन्तम्, अतः अपेक्षितानि रूपाणि सिद्ध्यन्ति इति पठितम्। ततः परम् अमैवाव्ययेन इति सूत्रं पठितम्। नाम उपपदसमासे एव इदं नियमनं कृतम्, यद् तत्र अमा एव तुल्यविधानं यदुपपदम् तदेव अव्ययेन सह समस्यते इति। स्वालङ्कारम् इति तत्र रूपसिद्धिः अस्माभिः कृता। प्रत्युदाहरणानि अपि दृष्टानि। तस्मिन्नेव क्रमे उपपदसमासस्य एव क्रमे अग्रे सूत्रमस्ति तृतीया प्रभृतीन्यन्यतरस्याम् इति। साक्षात् अमैवाव्ययेन इति सूत्रानन्तरम् इदं सूत्रम् अष्टाध्याय्यां वर्तते। तत्र तृतीया प्रभृतीनि इति प्रथमं पदं भवति, अन्यतरस्याम् इति द्वितीयं पदं भवति। तृतीया प्रभृतीनि इति प्रथमाविभक्तेः बहुवचनान्तं भवति नपुंसकलिङ्गे, अन्यतरस्याम् इति अव्ययं भवति। तत्र तृतीया प्रभृति येषां तानि तृतीया प्रभृतीनि एवं रीत्या बहुव्रीहिः समासः अस्मिन् पदे भवति। एवञ्च अस्य विग्रहः अस्माभिः अवगन्तव्यः। तत्र कथयति नाम तृतीया शब्देन अत्र किं ग्राह्यं तत् स्पष्टीकुर्वन् अस्ति। तृतीया शब्देन कः स्पष्टीकुर्वन् अस्ति? व्याख्याता। तृतीया शब्देन उपदंशस्तृतीयायाम् इत्यारभ्य, नाम तत्र अष्टाध्याय्यां तृतीयाध्यायस्य चतुर्थपादस्य 47 सूत्रं भवति। उपदंशस्तृतीयायाम् इति। तर्हि कथयति उपदंशस्तृतीयायाम् इत्यारभ्य अन्वच्यानुलोम्ने इति इत्यन्तसूत्रोपात्तानि उपपदानि विवक्षितानि। तर्हि तृतीया प्रभृतीनि इमानि भवन्ति, नाम इमानि सूत्राणि भवन्ति। तदर्थम् अस्माभिः एकवारम् अष्टाध्याय्यां तृतीयाध्यायस्य चतुर्थः पादः तत्रापि 47 सूत्रादारभ्य अन्वच्यानुलोम्ये एतत् सूत्रं यावत् सूत्राणि द्रष्टव्यानि। तत्र उपदंशस्तृतीयायां हिंसार्थानां समानकर्मकाणां ततश्च
अग्रिमं सूत्रं तत्र भवति कर्त्रोर्जीवपुरुषयोर्नशिवहोः ऊर्ध्वे शुषिपूरोः उपमाने कर्मणि च कषादिषु यथा विध्यनुप्रयोगः नैव इदन्न उपदंशस्तृतीयायाम् इत्यतः तृतीया प्रभृतीनि आरभ्यन्ते खलु तर्हि उपदंशस्तृतीयायाम् हिंसार्थानां समानकर्मकाणाम् इति ततः सप्तम्यां चोपपीडरुधकर्षः समासप्तौ प्रमाणे च अपादाने परीप्सायां द्वितीयायां च स्वाङ्गे ध्रुवे परिक्लिश्यमाने च विशिपतिपदिस्कन्दां व्याप्यमानासेव्यमानयोः इति ततः अस्य तितिषोः क्रियान्तरे कालेषु नाम्न्यादिशि ग्रहोः अव्ययेथाभिप्रेताख्याने क्रियः पाणौ तिर्यच्व्यपवर्गे स्वाङ्गे तस्प्रत्यये कृभ्वोः नाधार्थप्रत्ययेच्व्यर्थे तूष्णीमि भुवः अन्वच्यानुलोम्ये इति सप्तचत्वारिंशात् सूत्रादारभ्य सप्तचत्वारिंशं सूत्रं तृतीया प्रभृतीन्यतरस्याम् इति ततः आरभ्य चतुष्षष्टितमं सूत्रं यावत् चतुष्षष्टितमं सूत्रं भवति अन्वच्यानुलोम्ये इति एतत् सूत्रं यावत् तृतीया प्रभृतीनि सन्ति नाम यानि तृतीया प्रभृतीनि प्रकृते कथितानि सन्ति उपपदसमासप्रकरणे तर्हि किं कथयति इत्यन्तसूत्रोपात्तानि उपपदानि विवक्षितानि नाम येषु सूत्रेषु उपदंशस्तृतीयायाम् इत्यतः आरभ्य अन्वच्यानुलोम्ये इति सूत्रं यावत् यानि सूत्राणि वर्तन्ते तैः सूत्रैः यानि उपपदानि विहितानि वर्तन्ते नाम तेषु सूत्रेषु सप्तम्यन्तानि यानि पदानि सन्ति तैः सप्तम्यन्तैः पदैः येषां निर्देशः क्रियमाणः वर्तते नाम तत्रोपपदं सप्तमीस्थम् इति वयं जानीमः एव तर्हि तानि अत्र विवक्षितानि सन्ति इत्यर्थः अग्रे कथयति अमा इति अव्ययेन इति च अनुवर्तते अमैवाव्ययेन इत्यतः अमा अव्ययेन इति अनुवर्तते अग्रे कथयति एवकारस्तु नानुवर्तते कुतः अस्वरितत्वात् अस्वरितत्वं वर्तते नाम स्वरितत्वं न वर्तते स्वरितत्वाभावात् तस्य प्रकृते अनुवर्तनमपि नास्ति स्वरितचिह्नयुक्तानि पदानि अधिकारं वा अनुवर्तनं वा ज्ञापयन्ति इति वयं पूर्वं पठितवन्तः स्मः अतः प्रकृते स्वरितचिह्नं तु नास्ति तत् स्वरितत्वं कथम् अस्ति वा न वा इति तु वयम् आचार्यस्य व्यवहारेण एव अधुना ज्ञातुं शक्नुमः यतः इदानीन्तनपाठे तावत् सूत्रपाठे स्वरितचिह्नानाम् अभावः दृश्यते अतः आचार्यस्य व्यवहारेण एव सा व्यवस्था ज्ञातव्या भवति एवं खलु ततः अग्रे कथयति व्याख्याता अमा इत्येतद् अव्ययविशेषणं नाम अमा इति अव्ययस्य विशेषणम् अस्ति इत्यर्थः यत् अनुवर्तते तदाह किमाह मूले उपदंशस्तृतीयायाम् इत्यादिना उपदंशस्तृतीयायाम् इत्यादीनि उपपदानि अमन्तेन अव्ययेन सह वा समस्यन्ते इति तर्हि उदाह्रियते किं मूलकेन उपदंशं भुङ्क्ते मूलकोपदंशमिति उदाहरणं किं साधनीयं मूलकोपदंशम् उदाहरणद्वयं भवति मूलकेनोपदंशं भुङ्क्ते मूलकेन उपदंशम् इति मूलकोपदंशम् इति समस्यते वा समस्यन्ते इत्युक्तं खलु विकल्पेन समस्यन्ते इत्युक्तं खलु अतः तत्र
वयं पश्यामः यदि तर्हि उपदंशस्तृतीयायाम् इत्यस्य सूत्रस्य एव इदम् उदाहरणं भवति। किम्? मूलकोपदंशम् अथवा मूलकेन उपदंशं भुङ्क्ते इति कथयति अग्रे व्याख्याता। उपदंशस्तृतीयायाम् इति णमुल् नाम उपदंशस्तृतीयायाम् इत्यनेन सूत्रेण णमुल् इति प्रत्ययः भवति इत्यर्थः। उपदंशस्तृतीयायाम् इत्यस्य कः अर्थः इति चेत् तृतीयान्ते उपपदे तृतीयायाम् इत्यत्र सप्तमी विभक्तिः अस्ति खलु, अतः सप्तमी विभक्तित्वात् तृतीयानिर्दिष्टस्य उपपदत्वं भविष्यति इत्यर्थः। अतः एतादृशः सूत्रार्थः अवगन्तव्यः। कस्य उपदंशस्तृतीयायाम् यथा कर्मण्यण् इत्यादीनां सूत्रार्थः सामान्येन अस्माभिः अवगतः उपपदसमासप्रपञ्चप्रकरणावगमनाय, तदवद एव अत्रापि उपदंशस्तृतीयायाम् इत्यस्य सामान्यः अर्थः अवगन्तव्यः। ततः अस्य समासविधायकस्य सूत्रस्यापि प्रयोजनम्, अर्थः, उदाहरणं सर्वं स्पष्टं भविष्यति। एवं खलु? अतः उपदंशस्तृतीयायां किं कथयति? तृतीयान्ते उपपदे उपपूर्वात् दंशदशने इत्यस्मात् धातोः णमुल् इति प्रत्ययः भवति। एवं खलु? नाम अत्र उपपदं यद् वर्तते तत् तृतीयान्तं भवति, यथा मूलकेन इति। किञ्च अपि च दंश इति धातुः अस्ति, तस्मात् णमुल् इति प्रत्ययः भवति। णमुलः अम् अवशिष्यते। अतः मूलकेन दंश, मूलकटा दंश णमुल्, णमुल् इत्यस्य अम् अवशिष्यते। दंश अम् दंशम्, एवं खलु? अपि च उप इति उपसर्गः अपि तस्मात् धातोः पूर्वं स्यात्। अतः मूलक दंश अम्, मूलक उपदंश अम्, मूलक उपदंशम् मेलनेन प्रकृते एतेन सूत्रेण यत्र समासः भवति, केन? तृतीया प्रभृतिन्यन्यतरस्य, तत्र मूलकोपदंशम् इति तत्र उदाहरणं भवति। मूलकं नाम सस्यविशेषः, शाकविशेषः, मूली इति हिन्द्यां वदामः। तेन दष्ट्वा खादति, भुङ्क्ते इत्यर्थः। तेन कर्तयित्वा खादति, तेन दष्ट्वा खादति इति मूलकोपदंशं भुङ्क्ते इति उदाहरणस्य अर्थः अवगन्तव्यः। तत्र इदं सूत्रस्य उदाहरणम् अस्माभिः दृष्टं। प्रकृते तु विकल्पेन समासः भवति इत्युक्तम्। अतः यत्र समासः भवति तत्र तु मूलकोपदंशम् इति उपपदसमासः प्रकृतसूत्रेण भवत्येव। पुनः वा समस्यते इत्युक्तं खलु, नाम विकल्पेन एष समासः भवति, तर्हि तत्र वाक्यमपि पक्षे भवति, नाम मूलकेन उपदंशं भुङ्क्ते इति वाक्यमपि अस्ति एव। एवञ्च एवं रीत्या उदाहरणद्वयं सिद्धं भवति विकल्पेन। अग्रे कथयति व्याख्याता। अमा एव तुल्यविधानत्वात् पूर्वसूत्रेण नित्यं प्राप्ते विकल्पोऽयम्। नाम इदं प्राक्तनं यत् सूत्रं वर्तते तेन किमुक्तम्? अमा एव तुल्यविधानं यदुपपदं तदेव अव्ययेन सह समस्यते इत्युक्तम्। तर्हि अमा एव तुल्यविधानत्वात् प्राक्तनसूत्रेण नित्यतया प्राप्यते स्म। पश्यन्तु, प्रकृते अम् अपि एतेन एव सूत्रेण विहितं वर्तते। केन? उपदंशस्तृतीयायाम्। तर्हि अमैवाव्ययेन इत्यस्य सूत्रस्य कृते यद्यदपेक्षितं तत्तत्सर्वं वस्तुतः अस्मिन् उदाहरणे अपि अस्ति। कस्मिन् उदाहरणे? मूलकोपदंशम्, यत्र च अम् उपदंशस्तृतीयायाम् इत्यनेन विहितः वर्तते, अम् इति प्रत्ययः। अतः प्राक्तनसूत्रेण नित्यतया सह समासः प्राप्यते स्म।
परन्तु नित्यतया नापेक्षितः इति कृत्वा एतेन सूत्रेण तत्र विकल्पः क्रियते। नाम विकल्पार्थम् एतस्य सूत्रस्य आरम्भः कृतः। स्वादुङ्कारम् इत्येव वक्तुं शक्यते प्राक्तनसूत्रस्य उदाहरणं। तत्र स्वादुम् इति पृथक्, कारम् इति पृथक् इति असमासप्रयोगः तत्र न शक्यः, परन्तु प्रकृतस्थले विकल्पः अपेक्षितः, अतः कृत्वा अस्य सूत्रस्य आरम्भः कृतः इत्यर्थः। अग्रे कथयति, ननु मूलकेन इत्यस्य कश्चन अन्यः विचारः व्याख्यात्रा क्रियमाणः अस्ति, मूले तु अयं विचारः नास्ति। ननु मूलकेन इत्यस्य भुङ्क्ते इत्यत्र एव अन्वयात् उपदंशः इत्यत्र अनन्वयात् असामर्थ्यात् कथमिह समासः? पूर्वपक्षः उपस्थाप्यते। नाम समासं कर्तुं प्रकृते किञ्चन असामर्थ्यमस्ति भोः, तद् असामर्थ्यं कथं तदवगन्तव्यम्? मूलकेन उपदंशं भुङ्क्ते इति खलु वाक्यम् अस्ति। तर्हि तत्र मूलकं यद् वर्तते, नाम मूलकेन इति यत् पदं वर्तते, तस्य भुङ्क्ते इत्यत्र अन्वयः वर्तते। तर्हि मूलक इति पदस्य तृतीयान्तस्य भुङ्क्ते इति क्रियायाम् अन्वयः वर्तते। उपदंशम् इत्यत्र अन्वयः नास्ति, इत्यत्र सम्बन्धः नास्ति। उपदंश इत्यत्र कथयति अग्रे, उपदंश इत्यत्र अनन्वयात्, नाम अन्वयाभावात्, असामर्थ्यात्, असामर्थ्यं जायते खलु। यदा सामर्थ्यमपेक्षितं, सामर्थ्यं तत्रैव भविष्यति यत्र योग्यता इत्यादिना सम्बन्धः यत्र द्वयोः पदयोः मध्ये भवति। प्रकृते मूलकेन इत्यस्य अन्वयस्तु भुङ्क्ते इत्यत्र वर्तते, उपदंशम् इत्यत्र तु अन्वयः नास्ति। तर्हि अन्वयः नास्ति इति कृत्वा कथं समासः इति उच्यते इति पूर्वपक्षिणा कश्चन विचारः उपस्थाप्यते। इति चेत् मैवं, नाम एवं चेत् कथ्यते त्वया, तर्हि तथा न। कुतः? समाधानं कथयति यत् उपदंशनक्रियां प्रतीः मूलकस्य आर्थिकं कर्मत्वम् आदाय सामर्थ्यम् उपपाद्यम्। नाम प्रकृते उपदंशनक्रियाया वर्तते, सत्यम् अङ्गीकुर्मः, भुङ्क्ते इत्यत्र अन्वयः भवता प्रतिपाद्यमानः अस्ति अपि, कस्य? मूलकेन इत्यस्य। परन्तु उपदंशनक्रियाया वर्तते, तां क्रियां प्रति यत् मूलकं वर्तते तस्य आर्थिकं कर्मत्वम् अत्र उपपादनीयम्। आर्थिकं कर्मत्वम् अत्र स्वीकर्तव्यम्। आर्थिकं कर्मत्वम् आदाय सामर्थ्यस्य उपपत्तिः अत्र करणीया। आर्थिकं कर्मत्वं नाम अर्थगतं कर्मत्वम् इत्यर्थः। कस्य? मूलकस्य। यद्यपि तत्र तृतीया वर्तते, तृतीया तत्र करणे स्यात्, करणत्वात् तत्र तृतीया स्यात्, परन्तु अर्थगतं कर्मत्वं तत्र अस्माभिः उपपादनीयं स्यात्, अर्थगतं कर्मत्वं विवक्षणीयं स्यात्। तथा चेत् अर्थगतकर्मत्वद्वारा तस्य सामर्थ्यमायाति, अपि च तत्र समासः अपि भवितुम् अर्हति, समासाय क्लेशः नास्ति। अर्थगतस्य कर्मत्वस्य प्रकृते अभिप्रायः कः इति चेत्, नाम मूलकं यद् वर्तते तद् मूलकम् उपदंशं खादति इति वास्तविकतया बोधः अत्र भविष्यति। मूलकं यद् भवति, भूमौ यद् भवति, वयं कदाचित् भोजनसमये तद् सलादरूपेण अपि खादामः खलु। अतः मध्ये मध्ये यदा वयं भोजनं कुर्वन्तः भवामः तदा मूलकं स्वीकृत्य, मध्ये मध्ये मूलकखण्डं स्वीकृत्य वयं भोजनस्य रुचिवर्धनाय तत्र खादामः। नाम मूलकेन उपदंशं खादति, नाम वस्तुतः खादनं कस्य जायमानम् अस्ति? खादनम् आहारस्य जायमानम्
अस्ति, परन्तु आहारं सः मूलके मध्ये मध्ये सलादरूपेण, सलाद् इति भाषायाम् उच्यते, मूलकम् अपि मध्ये मध्ये खादन् वर्तते, तेन सह आहारस्य निगलनीकरणं सः कुर्वन् अस्ति इति। अतः आहारस्य सेवनाय मूलकं यद्यपि करणरूपं, परन्तु मूलकम् अपि सः खादन् अस्ति इति कृत्वा मूलकस्यापि तत्र अर्थगतं कर्मत्वम् अस्माभिः स्वीकर्तव्यम्। अर्थगतं च कर्मत्वम् आदाय तत्र सामर्थ्यम् उपपादनीयम्। तच्च सामर्थ्यम् उपपाद्य प्रकृते समासः वक्तुं शक्यते इति कश्चन विचारः मूलातिरिक्तः अत्र कृतः वर्तते। अग्रे कथयति, तृतीया तु प्रधानक्रियानुरोधात् परत्वाच्च उपपाद्या इति अन्यत्र विस्तरः। नाम तृतीया या वर्तते प्रकृते, क्व मूलकेन, तर्हि कर्मत्वम् आर्थिकं कर्मत्वं बहुभिः उपपादितं खलु, आर्थिकं कर्मत्वं यदि उपपादितं तर्हि तत्र द्वितीया कुतो न इति चेत् तत्र कथयति, नाम प्रधानक्रियानुरोधः, नाम प्रकृते प्रधाना क्रिया का वर्तते, भुङ्क्ते इति क्रिया प्रधाना क्रिया वर्तते, तस्याः अनुरोधात् परत्वाच्च, नाम परत्वं, नाम अष्टाध्याय्याः क्रमे परत्वं वर्तते कस्याः, तृतीयायाः, आदौ द्वितीया पश्चात् तृतीया इति भवति। परत्वाच्च उपपाद्या इति अन्यत्र विस्तरः। तृतीया प्रकृते एवं युक्त्या उपपादयितुं शक्यते इति कश्चन विचारः अन्यत्र कृतः अस्ति भोः, अन्यत्र अन्यस्मिन् ग्रन्थे उद्ग्रन्थे क्वचित् द्रष्टुं शक्यते अयं विचारः। अधिकायै जिज्ञासायै भवतु। अयं विचारः यद्यपि मूलेन कृतः, परन्तु व्याख्यात्रा उपस्थापितः, किञ्चित् अस्माभिः श्रुतः, यथा सामर्थ्यं यथामति तत्र विचारणा कृता। कदाचित् उद्ग्रन्थ पठनवेलायां पूर्णतया स्पष्टताम् एष विचारः गच्छेत् इति भावयामि। अन्यदुदाहरणम् अग्रे दत्तं वर्तते, किम् उच्चैःकारम् इति। तस्य कथयति अग्रे, उच्चैः कृत्वा इत्यत्र तु अव्यये यथाभिप्रेताख्याने क्रियः क्वाणमुलौ इति। नाम उच्चैः कृत्वा इति कश्चन प्रयोगः, तत्र तु अव्यये यथाभिप्रेताख्याने क्रियः क्वाणमुलौ एतेन सूत्रेण क्त्वा प्रत्ययोऽपि भवति, णमुल् प्रत्ययोऽपि भवति। तत्र नाम तेन सूत्रेण, केन सूत्रेण, अव्यये यथाभिप्रेताख्याने क्रियः क्वाणमुलौ इत्यनेन सूत्रेण, यत्र तु यस्मिन् पक्षे क्त्वा प्रत्ययः विधीयते तत्र उच्चैः कृत्वा इति भवति, यत्र णमुल् प्रत्ययः विधीयते तत्र उच्चैः कारम् इति रूपं भवति। तत्र रूपद्वये अपि उच्चैः कारम् इत्यस्मिन् विषये उच्यते। किम्? तत्र उच्चैः कारम् इत्यत्र उपपदत्वस्य अमा एव तुल्यविधानत्वाभावात् अमैवाव्ययेन इति अप्राप्तेन विकल्पः। यथा पूर्वमस्माभिः विचारः कृतः आसीत्, क्व अमैवाव्ययेन इत्यस्मिन् सूत्रे प्रत्युदाहरणविचारं स्मरेयुः भवन्तः। तत्र अग्रे भोजम् अग्रे भुक्त्वा इत्यत्र विभाषाग्रे प्रथमपूर्वेषु इत्यनेन सूत्रेण त्वापि विधीयते, अपि च णमुल्लपि विधीयते, तथा तु नापेक्षितम्। तर्हि अत्रापि तादृशी एव स्थितिः वर्तते। उच्चैः इति उपपदे सति तत्र कृ धातोः त्वा अपि भवति, णमुल्लपि भवति। नाम पक्षे त्वा भवति, अपरस्मिन् पक्षे णमुल् भवति इत्यर्थः। तथा चेत् तदेव अमा एव तुल्यविधानत्वाभावात्, अमा तुल्यविधानत्वाभावः प्रकृते वर्तते। नाम अमा एव तुल्यविधानत्वे सति प्रकृते अम्न विहितः वर्तते। प्रकृते अस्य उपपदत्वं नास्ति, परन्तु त्वा प्रत्ययेन तुल्यविधानत्वे सत्यपि प्रकृते उच्चैः इत्यस्य उपपदत्वम् अस्ति। अतः अमैवाव्ययेन इत्यनेन इत्यस्य प्राप्तिरेव नास्ति। अत्र उच्चैः कारम् इत्यस्य प्राप्तिरेव नास्ति। अतः
तेन प्राप्तिः नास्ति, तेन अप्राप्ते सति एतेन विकल्पेन समासः तत्र क्रियते। अतः उच्चैः कारम् इत्यपि इति समासरहितम्, अपि च उच्चैः कारम् इति समासयुक्तमपि रूपं भवति इत्यर्थः। एवं खलु? इति ह्यस्तन प्रत्युदाहरणविचारः अस्माकं यदि पूर्णतया स्पष्टः अस्ति तर्हि प्रकृतेपि पूर्णतया स्पष्टता भवति, क्लेशः एव तत्र नास्ति। आम्, यत्तु प्राक्तनम् उदाहरणं, प्रथमम् उदाहरणं यत् अत्र दत्तं मूलकेनोपदंशं, तत्र तु प्राप्तिः तेनैव आसीत्। केन? अमैवाव्ययेन। परन्तु तेन नित्यतया प्राप्तिः आसीत्। एतेन विकल्पः तस्मिन् उदाहरणे कृतः। उपदंशस्तृतीयायाम् इत्यनेन तत्र णमुल्भवति। उच्चैः कारम् इत्यत्र तु विकल्पेन क्त्वाणमुलो भवति भवतः। अतः प्राक्तनसूत्रेण तत्र उपपदसमासः प्राप्तः एव नासीत्। अतः अप्राप्तौ सत्याम् एतेन सूत्रेण तत्र विकल्पेन समासविधानं कृतम् अमन्तस्य। अतः उच्चैः कारम् इति विभक्तमपि उच्चैः कारमिति समस्तमपि प्रयोगं वयं प्राप्नुमः। तत्र समासविधानस्य असमासविधानस्य च फलं कथयति अग्रे व्याख्याता। यद्यपि मूले तु न, परन्तु किमर्थं समासः, कुतः विकल्पेन च पक्षे च कुतः समासाभावः इति कथयति। किं कथयति? समासपक्षे आदिर्णमूल्यन्यतरस्याम् इति, नाम यस्मिन् पक्षे समासः क्रियते, नाम समस्तपदं यद्वर्तते तत्र आदिर्णमूल्यन्यतरस्याम् इति कृदुत्तरपदप्रकृतिस्वरः आद्युदात्तत्वं, नाम आदिर्णमूल्यन्यतरस्याम् इत्यनेन आद्युदात्तत्वं भवति। कृद उत्तरपदप्रकृतिस्वरः भवति आद्युदात्तत्वं, नाम आद्युदात्तत्वम् एतेन विधीयते। केन? आदिर्णमूल्यन्यतरस्याम्। तच्च तदैव सम्भवति यदा वयं प्रकृतिसमासं कुर्मः। यदा तु समासं न कुर्मः तदा, अथवा समासाभावपक्षे तत्रापि प्रयोजनमस्ति। कथयति किम्? असमासपक्षे तु उच्चैरिति फिट् सूत्रेण अन्तोदात्तत्वम् इति फले भेदः। असमासपक्षे अन्तोदात्तत्वं भवति, समासपक्षे आद्युदात्तत्वं भवति। अतः समासं विधाय आद्युदात्तत्वं समस्तपदस्य लभ्येत, अपि च असमासपक्षे अन्तोदात्तत्वं लभ्येत। तदर्थम् अत्र विकल्पेन समासारम्भः कृतः वर्तते। अपि च आद्युदात्तत्वम् अन्तोदात्तत्वं किमर्थं क्रियते, तस्य किं प्रयोजनम् इति तु सर्वं वयं स्वरप्रकरणे विस्तरेण ज्ञास्यामः, तत्र विस्तरेण पठिष्यामः। यतः स्वरभेदकारणात् अर्थभेदः अपि भवति इति स्वरप्रकरणे विस्तरेण पठिष्यते। सद्यः समासकरणस्य असमासकरणस्य च यत् प्रयोजनमस्ति तत् प्रयोजनम् अस्माभिः अत्र ज्ञातम्। इदानीं प्रत्युदाहरणम् उपस्थापयति व्याख्याता। मूले तु प्रत्युदाहरणं न दत्तं वर्तते, परन्तु व्याख्यात्रा उच्यते। किम्? अमन्तेन इति किम्? अमन्तेन इति किमर्थम् उक्तम्? सूत्रार्थः कृतः खलु। उपदंशस्तृतीयायाम् इत्यादीन्युपपदानि अमन्तेन अव्ययेन। अमन्तस्य च अव्ययत्वं भवति इति अस्माभिः ह्यः श्रुतमेव कृण्मेजन्तः इत्यनेन। तर्हि अमन्तेन अव्ययेन इति न उच्येत यदि, तर्हि उमन्तेन अव्ययेनापि समासः भविष्यति। उमन्तम् अव्ययं किम्? तुमुन् प्रत्ययान्तम् उमन्तम् अव्ययं भवति। अतः वदति प्रत्युदाहरणं किम्? पर्याप्तो भोक्तुम् इति। तत्र पर्याप्तिवचनेष्वलमर्थेषु इत्यनेन सूत्रेण तुमुन् प्रत्ययः भवति। अतः यदि अमन्तेन इति, नाम अमैवाव्ययेन इत्यतः अम इत्यस्य अनुवृत्तिः न स्वीक्रियेत, तर्हि प्रकृते अमन्तभिन्नेन सह अपि समासः भवति। तर्हि पर्याप्तभोक्तुम् इति समस्तं वयं प्रयोगम् अनिष्टं प्राप्स्यामः, यस्तु नापेक्षितः। अतः अमन्तेन इत्येव उच्यते इत्यर्थः। मन्ये
एतावतः विषयस्य स्पष्टता स्यात् श्रोतॄणां भवताम्। एवञ्च एतावता उपपदसमासस्य इदं तृतीयं सूत्रमपि अस्माभिः पठितं। प्रथमम् उपपदमतिं, द्वितीयम् अमैवाव्ययेन, तृतीयं तृतीया प्रभृतिं न्यन्यतरस्याम् इति। चतुर्थं सूत्रम् अधुना पठनीयमस्ति। अग्रे सूत्रं वर्तते त्वाच इति। तत्र त्वा इति प्रथमान्तं पदं भवति। च इति तत्र अव्ययपदं भवति। साक्षात् अष्टाध्यायीक्रमानुसारमेव वयं गच्छन्तः स्मः। अष्टाध्याय्यां तृतीया प्रभृतिं न्यन्यतरस्याम् इत्यनन्तरं त्वाच इति सूत्रं वर्तते। एवं तर्हि त्वाच इत्यत्र कथयति। किं कथयति व्याख्याता? तृतीया प्रभृतीनि इति पूर्वसूत्रमनुवर्तते। तृतीया प्रभृतिं न्यन्यतरस्याम् इति सूत्रं प्रकृते अनुवर्तते। पदपरिचयं कारयन्नस्ति व्याख्याता। विशेषः कश्चन तत्र अस्ति, अतः पदपरिचयं कथयन्नस्ति। किं त्वेति तृतीयार्थे प्रथमा त्वा नाम प्रकृते त्वा इति यत्पदं श्रूयते तत्र प्रथमा विभक्तिः अस्ति भोः। अपि च सा प्रथमा विभक्तिः तृतीयार्थे प्रयुक्ता वर्तते। तृतीयार्थे प्रथमायाः विभक्तेः प्रयोगः प्रकृते कृतः वर्तते इति। नाम प्रकृते तृतीयार्थः अपेक्षितः, तृतीयार्थस्य प्रकृते अपेक्षा वर्तते। किञ्च कथयति टायां सुपां सुलुक् पूर्वसवर्णः। नाम केषाञ्चन अन्येषां मतम् उपस्थापयति। नाम भोः केचन अन्ये ये आचार्याः सन्ति ते आचार्याः वदन्तः सन्ति अथवा वदन्ति भोः प्रकृते तृतीयायां प्रथमा नास्ति, प्रकृते क्त्वा इति पदं तृतीया विभक्त्यन्तमेव अस्ति इति। क्त्वा इति तृतीया विभक्तेः एकवचनमेव अस्ति इति कुतः कथयति अग्रे तेषां मतम् उपपादयति। टायां नाम टा इति प्रत्यये परतः टा इति प्रत्ययः भवति। अतः सुपां सुरुपूर्वसवर्णात् ध्येयाडाड्यायाजालः इत्यनेन सूत्रेण तत्र त्वा आ इत्यवस्थायां पूर्वसवर्णदीर्घः भवति त्वा इत्येव लभ्यते। यथा विश्वपा इति शब्दस्य तत्र तृतीया विभक्तेः एकवचने विश्वपा इति वयं प्राप्नुमः खलु, तद्वद् त्वा इत्यस्यापि तृतीया विभक्तेः एकवचने क्त्वा इत्येव भवति इत्यर्थः। इति अपरे आचार्याः कथयन्ति इत्यर्थः। अतः त्वा इत्यपि प्रकृते तृतीयान्तं वर्तते इत्यर्थः। इति तृतीयान्तं वर्तते इति केचन आचार्याः कथयन्ति। तदाह तृतीयेति सूत्रार्थः द्रष्टव्यः। किं तृतीया प्रभृतीनि उपपदानि। तृतीया प्रभृतीनि कानि ज्ञानि अस्माभिः तदेव उपदंशस्तृतीयायाम् इत्यतः आरभ्य अन्वच्यानुलोम्ये एतावत्पर्यन्तं यानि सूत्राणि गतसूत्रारम्भवेलायां पठितानि आसन् अष्टाध्याय्याः क्रमानुसारं तानि सूत्राणि प्रकृते तृतीया प्रभृतीनि यथावत् ग्राह्यानि। तृतीया प्रभृतीनि उपपदानि नाम तैः निर्दिष्टानि यानि उपपदानि तानि उपपदानि त्वान्तेन सह समस्यन्ते। नाम त्वा प्रत्यान्तेन सह तेषाम् उपपदानां समासः भवति, विकल्पेन समासः भवति इत्यर्थः। तत्र उदाहरणम् अग्रे दास्यते। उच्चैः कृत्य उच्चैः कृत्वा इति कथयति। किं कथयति? ननु उपदंशस्तृतीयायाम् इत्यतः प्रागेव समानकर्तृकयोः इति क्त्वाविधेः पाठात् कथमुच्चैः कृत्वा इत्युदाहरणम्। एवं खलु नाम उपदंशस्तृतीयायाम् इत्यतः प्रागेव त्वाप्रत्ययविधायकं यत् शास्त्रं वर्तते किं समानकर्तृकयोः पूर्वकाले
तेन क्त्वा प्रत्ययः क्रियते। तत्रापि अलङ्खल्वोः प्राचाम् इत्यादि सूत्रात् क्त्वा इति अनुवर्तते। अतः तेन तत्तु सूत्रं न क्त्वा प्रत्यय विधायकं यत् सूत्रं वर्तते तत्तु तृतीया प्रभृतिषु नान्तर्भवति, तत्तु ततः पूर्वमेव अस्ति। किं तद् समानकर्तृकयोः पूर्वकाले प्रसिद्धं सूत्रं क्त्वा प्रत्यय विधायकं। तर्हि कथं कथयति? तदेव कथयति। क्त्वाविधेः पाठात् कथमुच्चैः कृत्वा इत्युदाहरणं। तर्हि उच्चैः कृत्वा इति उदाहरणं कथं सम्भवति? क्त्वाप्रत्ययविधायकं तु नाम समासाय इदम् उदाहरणं कथं स्वीक्रियते? नाम क्त्वाप्रत्ययविधायकं शास्त्रं तु तृतीया प्रभृतिभ्यः प्रागेव अस्ति। तृतीया प्रभृतिषु नान्तर्भवति, अर्थात् उपदंशस्तृतीयायाम् इत्यतः आरभ्य अन्वच्यानुलोमे इति सूत्रं यावन्ति सूत्राणि पठितानि तावत्सु सूत्रेषु इदं सूत्रं नास्ति। किं समानकर्तृकयोः पूर्वकाले क्त्वाविधायकं सूत्रं नास्ति इत्यत आह। नाम एतादृशशङ्कायां जातायां कथयति। किं कथयति? अव्यये यथेति मूले कथयति। अव्यये यथाभिप्रेताख्याने क्त्वाणुमूलौ। कथं सूत्रं समग्रम्? अव्यये यथाभिप्रेताख्याने क्रियः क्त्वाणुमूलौ इति। एतेन सूत्रेण अत्र क्त्वा प्रत्ययः भवति भोः इत्यर्थः। नाम एतेन सूत्रेण इत्यर्थः नाम प्रकृते समानकर्तृकयोः पूर्वकाले इत्यनेन क्त्वा प्रत्ययः वर्तते। उच्चैः कृत्वा इत्यत्र तथा न शङ्कनीयम्। प्रकृते अव्यये यथाभिप्रेताख्याने क्रियः क्त्वाणुमूलौ इत्यनेन क्त्वा प्रत्ययः विधीयते। तच्च सूत्रं तृतीया प्रभृतिषु अन्तर्भवत्येव। उपदंशस्तृतीयायाम् इत्यतः आरभ्य अन्वच्यानुलोम्ये इत्येतावत्पर्यन्तं यानि सूत्राणि तेषु सूत्रेषु अस्य अन्तर्भावः अस्ति एव। अतः तेन क्त्वा प्रत्ययः अत्र मन्तव्यः। किमर्थं समानकर्तृकयोः पूर्वकाले इत्यनेन प्रकृते क्त्वा प्रत्ययः न भवति? किमर्थम् अव्यये यथाभिप्रेताख्याने क्रियः क्त्वाणुमूलौ इत्यनेन एव प्रकृते क्त्वा प्रत्ययः भवति इत्यस्मिन् विषये तु वयम् अग्रे पठिष्यामः। कृदन्त प्रकरणे अस्मिन् विषये स्पष्टीकरणं भविष्यति इत्यर्थः। तर्हि रूपं सिद्धं भवति खलु। उच्चैः कृत्वा यदा समासं कुर्मः उच्चैः इति उपपदे सति कृ धातोः क्त्वा प्रत्ययः भवति। उच्चैः कृत्वा इति असमासावस्था। समासावस्थायां तु किं तद् समानपूर्वयोः नैव नाम त्वास्थाने ल्यप् येन विधीयते। समासेनै पूर्वे क्वो ल्यप् इत्यनेन सूत्रेण त्वास्थाने ल्यप् प्रत्ययः क्रियते। उच्चैः कृत्य इति रूपं सिद्धं भवति। समस्तपदं सिद्धं भवति इत्यर्थः। प्रत्युदाहरणं कथयति। किं कथयति? तृतीया प्रभृतीनीति किम्? तृतीया प्रभृतीनि इति गतसूत्रात् तस्य अत्र अनुवर्तनं कुतः? एतदर्थं यत् अलङ्कृत्वा इति प्रयोगे खलु कृत्वा इति च प्रयोगे समासः न स्यात्। कुतः? प्रकृते समासविधानं येन सूत्रेण कृतं वर्तते तत् सूत्रं तृतीया प्रभृतिषु नान्तर्भवति। एवं खलु? कथयति अग्रे। अलङ्खल्वोः प्रतिषेधयोः प्राचान्त्वा इत्येतद् उपदंशस्तृतीयायाम् इत्यतः पूर्वमेव पठितम्। प्रत्युदाहरणे प्रथमं प्रत्युदाहरणं किं दत्तम्? अलङ्कृत्वा इत्यस्मिन् उदाहरणे अपि तत्र अस्मिन् उदाहरणे क्त्वा प्रत्ययः एतेनैव केन? अलङ्खल्वोः प्रतिषेधयोः प्राचान्त्वा इत्यनेन। पुनश्च खलु कृत्वा इत्यत्रापि तेनैव सूत्रेण क्त्वा प्रत्ययः भवति। प्रत्युदाहरणद्वयेपि क्त्वा प्रत्ययः तेनैव भवति। परन्तु क्त्वा प्रत्ययविधायकम् इदं सूत्रं किं सूत्रम्? अलङ्खल्वोः प्रतिषेधयोः प्राचान्त्वा तृतीया प्रभृतिषु नान्तर्भवति। नाम उपदंशस्तृतीयायाम् इत्यतः आरभ्य अन्वच्यानुलोम्ये इति सूत्रं यावन्ति सूत्राणि पठितानि तेषु सूत्रेषु इदं नान्तर्भवति इत्यर्थः। ततः पूर्वमेव पठितं। तदेव कथयति। इत्यतः पूर्वमेव पठितम् इत्यर्थः। अतः कथयति। अतः तद्विहितत्वो मान्तेन सह
समासाभावात् न लिपिति भावः तर्हि तदेव तो मान्तेन सह समासाभावात् नाम प्रकृते अतः तद्विहितः त्वः नाम तेन विहितः यः त्वा प्रत्ययः अस्ति तस्य त्वा प्रत्ययस्य मान्तेन सह समासाभावात् मान्तेन इति कथम् उच्यते अत्र अस्यां पङ्क्तौ मम किञ्चित् विप्रतिपत्तिः अस्ति। मान्तेन इति न वक्तव्यं, क्तान्तेन इति वक्तव्यं, त्वान्तेन इति वक्तव्यं। नाम त्वा प्रत्ययान्तेन सह समासाभावात्, नाम त्वा प्रत्ययान्तेन सह समासः न भवति। कुतः न भवति? त्वा च इति सूत्रस्य परिधौ अयं त्वा प्रत्ययः नान्तर्भवति इति कृत्वा। अतः मान्तेन इति अपनीय प्रकृते त्वान्तेन इति वक्तव्यं व्याख्यातुः पङ्क्तौ इति मम भाति। समासाभावात् न ल्यपिति भावः, ल्यप् प्रत्ययः न भवति इत्यर्थः। कुतः क्वान्तेन इति वक्तव्यं मान्तेन इत्यस्य स्थाने? यतः मान्तस्य तु प्रसङ्गः एव नासीत्, प्रकृते तु त्वा च इति नाम त्वा प्रत्ययान्तेन सह समासप्रसङ्गः प्रकृते जायमानः अस्ति। अतः अयं लेखनदोषः स्यात्, त्वान्तेन इति वक्तव्यम् इति मम भाति। तथापि प्रकारान्तरेण सङ्गतिः यदि स्यात् तर्हि श्रोतृभिः अहं परामर्ष्टव्यः भवतु। कथयति इत्युपपदसमासाः, नाम एतावत्पर्यन्तम् उपपदसमासाः समाप्ताः इत्यर्थः। एवञ्च उपपदसमासानाम् अस्माभिः समग्रमपि प्रपञ्चम् एतावत्पर्यन्तम् आलोटितम्। एतावान् विषयः यदि अस्माकं बुद्धौ अस्ति तर्हि धैर्येण उपपदं नाम किं तद् उपपदं पुरस्कृत्य वयम् उपपदसमासविधानं कर्तुं शक्नुमः। तत्र यः कोऽपि क्लेशः न भवति इति। तर्हि इतः परं वयं प्रकरणान्तरे प्रविशन्तः स्मः। कथयति अवतरणिकां, नाम तत्पुरुषस्य अवान्तरप्रकरणस्य अवतरणिकानिमित्तं कथयति। अथ तत्पुरुषेषु असाधारणसमासान्तान् वक्तुम् उपक्रमते। तत्पुरुषसमासव्यवस्थासु इदानीं नाम तत्पुरुषसमासाः ये एतावत्पर्यन्तम् अस्माभिः पठिताः, तत्पुरुषसमासप्रकाराः ये पठिताः, तेषु क्वचित् समासान्तव्यवस्था अस्माभिः द्रष्टव्या वर्तते। समासान्ताः इत्यधिकारः अस्माभिः अव्ययीभावप्रकरणे विचारितः। तत्र पञ्चमाध्यायस्य चतुर्थपादस्य अष्टषष्टितमात् सूत्रात् समासान्ताः, अष्टषष्टितमं सूत्रं समासान्ताः इति वर्तते। तत्र आपादपरिसमाप्तिं यावत् तस्य अधिकारः गच्छति। अतः केचन समासान्तप्रत्ययाः अव्ययीभावसम्बद्धाः अस्माभिः अव्ययीभावप्रकरणे पठिताः। अधुना तत्पुरुषसमाससम्बद्धाः केचन प्रत्ययाः अत्र इदानीं पठिष्यन्ते। अतः तदेव कथयति तत्पुरुषेषु समासान्तान् वक्तुम् उपक्रमते अर्थात् आरभते इत्यर्थः। तत्र आद्यं सूत्रं भवति तत्पुरुषस्याङ्गुले सङ्ख्याव्ययादेः इति। तत्र तत्पुरुषस्य इति षष्ठीविभक्तेः एकवचनान्तं प्रथमं पदं भवति। अङ्गुलेः इति पञ्चम्यन्तं पदं भवति। संख्याव्ययादेः अङ्गुलेः इत्यपि षष्ठ्यन्तमेव पदं वर्तते। षष्ठ्यन्तमेव, अतएव अङ्गुल्यन्तस्य इति अर्थः अग्रे करिष्यते। अस्तु, संख्याव्ययादेः, संख्या च अव्ययं च संख्याव्यये ते आदीयस्य
सः संख्याव्ययादिः तस्य संख्याव्ययादेः अग्रे विग्रहादिकम् एतेन व्याख्यात्रापि वक्ष्यते। एतावता पदच्छेदः अस्माभिः दृष्टः। कथयति अच् प्रत्यन्वव पूर्वात् सामलोम्नः पूर्वात् इत्यस्मात् सूत्रात् अजित्यनुवर्तते। अच् इत्यस्य अनुवर्तनं भवति। समासान्तः इत्यधिकृतं समासान्ताः इत्यस्य अधिकारः अस्ति एव। तेन समासस्य अन्तावयवः इति लभ्यते। नाम समासान्ताधिकारवशात् नाम समासस्य नाम समासः समस्तपदं यद्वर्तते तस्य समस्तपदस्य अन्तावयवः कः यः इदानीं प्रत्ययः विधास्यते सः नाम समासान्तप्रत्ययः सः भवति इति एतादृशः अर्थः लब्धः भवति इत्यर्थः। अग्रे कश्चन विचारः। प्रत्ययः परश्च इत्यधिकारात् अच् प्रत्ययस्य तत्पुरुषात् अच् प्रत्ययस्य तत्पुरुषात् परत्वेपि तस्य तदवयवत्वात् अंगुलेः इति अवयवषष्ठी इति। नाम अच् प्रत्यन्वव पूर्वात् सामलोमनः इत्यस्मात् सूत्रात् अच् इति अनुवृत्तं खलु। सः अच् कश्चन प्रत्ययः वर्तते। तस्य विषये कथयति। नाम प्रत्ययः यदि अस्ति सः परश्च नाम परः एव भवति। प्रत्ययः परश्च इति अधिकारात् अच् प्रत्ययस्य तत्पुरुषात् परत्वेपि नाम तत्पुरुषात् परत्वे सत्यपि तस्य तदवयवत्वात् नाम सः समासान्तः यः प्रत्ययः अस्ति सः तस्य तत्पुरुषस्य एव अवयवरूपः भवति। तदवयवत्वात् तस्य नाम समासस्य एव अवयवः समासान्तः भवति। यदि तस्य अवयवः न स्यात् तर्हि सः समासान्तः कथं स्यात्? तस्मात् भिन्नः स्यात् सः, तस्मात् पृथक् स्यात् सः। अंगुलेः इति अवयवषष्ठी। अतः अंगुलेः इत्यत्र अवयवषष्ठी अस्माभिः अवगन्तव्या। षष्ठी स्थाने योगा अथवा तत्र षष्ठ्याः नियामिका काचित् परिभाषा अत्र नोपतिष्ठते। कुतः? एषा अवयवषष्ठी अस्ति, स्थाने योगा षष्ठी एषा नास्ति इति युक्त्या प्रतिपाद्यते इति कश्चन विचारः। अतएव अंगुलेः इति तत्र षष्ठी विभक्तिः अस्ति। अग्रे कथयति अंगुलेः इति तत्पुरुषविशेषणं तदन्तविधिः। तत्पुरुषस्य विशेषणं भवति। अतः येन विधिस्तदन्तस्य इत्यनेन तदन्तविधिः लभ्यते इत्यर्थः। तदाह संख्याव्ययादेरिति। सूत्रार्थं पश्यामः। संख्याव्ययादेः अस्य च विग्रहः पूर्वम् उक्तः एव आसीत्। व्याख्यात्र अपि यत्र सूच्यमानः वर्तते। संख्या च अव्ययं च संख्याव्यये ते आदीयस्य इति विग्रहः। तर्हि संख्या च प्रकृते सूत्रार्थं वयं पश्यन्तः स्मः। संख्याव्ययादेः अंगुल्यन्तस्य नाम तादृशः कश्चन शब्दः नाम समस्तशब्दः समस्तपदं तादृशम् अथवा समस्तशब्दः कश्चन तादृशः यः शब्दः अंगुल्यन्तः वर्तते। नाम तत् यस्य अन्ते अंगुली इति शब्दः वर्तते। अपि च पूर्वपदं संख्यावाचकं भवतु अथवा अव्ययवाचकम् अथवा अव्ययं स्यात् पूर्वपदम्। अनयोः कश्चन एकः स्यात् पूर्वपदत्वेन। एवं सूत्रार्थः अस्ति। अंगुल्यन्तस्य तत्पुरुषस्य समासान्तः प्रत्ययः भवति। सः प्रत्ययः अच् इत्युच्यते। उदाहरणं साधनीयमस्ति। द्व्यङ्गुलं तस्य विग्रहः मूले कृतः। द्वे अंगुली प्रमाणम् अस्य द्व्यङ्गुलं दारु। तत्र द्वे अंगुली प्रमाणम् अस्य इति तु लौकिकविग्रहः। अलौकिकविग्रहः कथं स्थापनीयः? द्वि औ अंगुली औ इति।
तत्र तद्धितार्थोत्तरपदसमाहारे च इति सूत्रं विस्तरेण अस्माभिः पठितं। तेन सूत्रेण द्विगुसमासः भवति, एवं खलु। अतः द्विगुसमासे सति तत्र आदौ प्रमाणार्थे द्वयसतिदग्नैमात्रचः एते प्रत्ययाः प्राप्नुवन्ति। केन? प्रमाणे द्वयसतिदग्नैमात्रचः स्त्रीप्रत्ययप्रकरणे किञ्चित् चर्चा जाता आसीत्। ततः प्रमाणे लः, तत्र लः इति लुकः संज्ञा प्राचामाचार्याणां मते। प्रमाणार्थे गम्यमाने लुक् भवति। द्विगोर्नित्यं, द्विगोस्तु नित्यं लुक् भवति, नाम प्रमाणार्थपरकः द्वयसच् अथवा दग्नै अथवा मात्रच् इत्यादि कश्चन प्रत्ययः अत्र प्राप्तः भवति, परन्तु प्रकृते द्विगुसमासः वर्तते इति कृत्वा द्विगुसमासात् तस्य प्रमाणार्थकप्रत्ययस्य द्वयसजादिकस्य कस्यचित् लुक् भवति, सः न तिष्ठति, लुकं प्राप्नोति। तर्हि का स्थितिः अवशिष्टा? द्वि अङ्गुली, अङ्गुलि, द्व्यङ्गुलि, यणं विधाय द्व्यङ्गुलि इत्येव अवशिष्टम्। द्व्यङ्गुलि इत्यत्र समासः कृतः वर्तते। केन? तद्धितार्थोत्तरपदसमाहारे च इत्यनेन समासः कृतः वर्तते। स च समासः कः समासः? सः समासः तत्पुरुषसमासः वर्तते। अतः तत्पुरुषात् अस्मात् किञ्च संख्यादित्वमपि वर्तते, अङ्गुल्यन्तम् अपि वर्तते। कस्य? द्व्यङ्गुलि इत्यस्य शब्दस्य संख्यादित्वं वर्तते, अङ्गुल्यन्तत्वं वर्तते, तत्पुरुषसमासत्वम् अस्य वर्तते। अतः अस्मात् अच् प्रत्ययः तत् कथयति। किं? द्व्यङ्गुलिशब्दात् अचि अच् प्रत्ययः विधीयते। का स्थितिः जायते? द्व्यङ्गुलि अचः अ इति अवशिष्यते, द्व्यङ्गुलि अ इति अवशिष्यते। अचि तस्य तद्धित्वात्, तस्मिन् परे, नाम तस्य अचः तद्धितसंज्ञा वर्तते। यतः केन सह विधीयते? तत्पुरुषस्याङ्गुलेः संख्याव्ययादेः इत्यनेन विधीयते। स च तद्धिताधिकारे अपि पठितः वर्तते। यतः तद्धिताधिकारे एव समासान्ताधिकारः अपि अन्तर्भवति। अतः समासान्ताः सर्वेपि प्रत्ययाः तद्धितप्रत्ययाः एव भवन्ति। अतः तस्य तद्धितत्वं वर्तते। तस्य तद्धितत्वात् तस्मिन् परे, नाम तस्मिन् अच् इति प्रत्यये परे यस्येति च इत्यनेन इकारलोपः भवति। नाम स्वादि प्रत्यय अस्ति सः, अतः यस्येति च, स्वादि तद्धितसंज्ञकश्च वर्तते, अतः यस्येति च इत्यनेन द्व्यङ्गुलि इत्यत्र लकारोत्तरवर्ती यः इकारः, तस्य इकारस्य लोपः भवति इत्यर्थः। अतः द्व्यङ्गुल् अव्यङ्गुल इति आयाति। द्व्यङ्गुल इत्यवस्थायां ततः परं सु अम् इत्यादिकं विधाय द्व्यङ्गुलम् इति रूपं सिद्ध्यति इत्यर्थः। तर्हि द्व्यङ्गुलं किं? दारु। दारु नाम काष्ठं, नाम यस्य द्वे अङ्गुली द्व्यङ्गुलपरिमितं परिमाणं यस्य भवति तादृशं दारु इदं द्व्यङ्गुलम् इत्युच्यते। मया मम मातृभाषा स्मर्यते। तत्र वयं वदामः आङ्गळ, आङ्गळ इति। एकाङ्गळ, दोवाङ्गळ, तीनाङ्गळ एवं वदामः। तर्हि तत् अङ्गुल इति शब्दादेव अस्माकं मातृभाषायामपि प्रविष्टम्, आङ्गुळ इति यद् वदामः। एवमेव अन्याः भाषाः अपि संस्कृतादेव उद्भूताः इति वयं तत्र तत्र तुलनां कर्तुं शक्नुमः। अस्तु, इदम् एकम् उदाहरणम्। उदाहरणान्तरं वर्तते निरङ्गुलमिति। तत्र निरादयः क्रान्ताद्यर्थे पञ्चम्या इति वार्तिकं पठितं खलु। तेन वार्तिकेन समासः कस्य? निर अपि च अङ्गुल इत्यस्य। प्रकृते निर इत्यस्य अव्ययत्वं वर्तते। अतः निरङ्गुली इति साध्यते आदौ। निरङ्गुली इत्यस्य अव्ययपूर्वत्वं वर्तते, पूर्वकत्वं वर्तते, अपि च अङ्गुल्यन्तं च वर्तते। अतः अच् इति प्रत्ययः भवति। अतः द्व्यङ्गुली इत्यस्मात् अच्, पूर्वदेव यस्येति च इत्यनेन इलोपः भवति। द्व्यङ्गुल्
अ द्व्यङ्गुल सु अम् द्व्यङ्गुलम् इति रूपं सिद्धं भवति। अतः एतस्य समासस्य इदम् अन्यदुदाहरणम् इत्थं ज्ञातव्यम्। एवञ्च प्रकृते तत्पुरुषसमासे प्रथमा एषा व्यवस्था अस्माभिः पठिता। अग्रिमं सूत्रम् अस्ति अहः सर्वैकदेशसङ्ख्यातपुण्याच्च रात्रेः इति। समासान्तप्रकरणे षडशीतितमं सूत्रं पठितं तत्पुरुषस्याङ्गुलेः संख्याव्ययादेः चतुर्थपादस्य। सप्ताशीतितमं नाम साक्षात् अग्रिममेव सूत्रम् इदानीं समासान्तप्रकरणे अस्माभिः पठ्यमानं वर्तते। अहः सर्वैकदेशसङ्ख्यातपुण्याच्च रात्रेः इति। सूत्रे पदच्छेदं पश्यामः सर्वादौ तु। अहः सर्वैकदेशसङ्ख्यातपुण्यात् प्रथमं पदं किम्? अहः सर्वैकदेशसङ्ख्यातपुण्यात् इति पञ्चम्यन्तं पञ्चमी विभक्तेः एकवचनं भवति। तत्रापि कथं विग्रहः ज्ञातव्यः इति चेत् अहश्च सर्वश्च एकदेशश्च सङ्ख्यातश्च पुण्यञ्च। अहः सर्वैकदेशसङ्ख्यातपुण्यानि ते पुण्यम् अहः सर्वैकदेशसङ्ख्यात समाहारद्वन्द्वं चेत् समाहारद्वन्द्वम् अत्र स्वीकुर्मश्चेत् अहः सर्वैकदेशसङ्ख्यातपुण्यं तस्मात् अहः सर्वैकदेशसङ्ख्यातपुण्यात् च द्वितीयं पदं च अव्ययपदं भवति। रात्रेः इति तदेव षष्ठ्यन्तं पदम् अत्र तदेव अवयवषष्ठी यथा अस्माभिः पूर्वम् अङ्गुलेः इत्यत्र आश्रिता तद्वत् अत्रापि रात्रिशब्दस्य इति अर्थः आयाति। नाम रात्रिशब्दस्य अवयवरूपः एषः समासान्तः प्रत्ययः कश्चन आगमिष्यति कः अच् इति। नाम यथा पूर्वम् अर्थः कृतः तद्वदेव अत्रापि अर्थः क्रियते इत्यर्थः। इति पदच्छेदः दृष्टः। किं कथयति तत्र? व्याख्याता अहं सर्व एकदेश संख्यात पुण्य एभ्यः परस्य रात्रिशब्दस्य इत्यर्थः। अग्रे कथयति अहन्नादि पूर्वपदकस्य रात्र्यन्तस्य तत्पुरुषस्य इति यावत् सूत्रार्थं पश्यन्तु। सूत्रार्थः कः कृतः? एभ्यः रात्रेः अच् स्यात् चात् संख्याव्ययादेः। नाम एभ्यः केभ्यः? अहः सर्वैकदेशसङ्ख्यातपुण्यात्। नाम एतेषु कश्चन शब्दः तस्मात् परः यदि रात्रिशब्दः भवति तस्य रात्रिशब्दस्य अच् इति समासान्तः प्रत्ययः विधीयते इति। तस्यैव सरलीकृत्य कथयन्नस्ति। किम्? अहन् कः व्याख्याता? किम्? अहन्नादिपूर्वपदकस्य रात्र्यन्तस्य तत्पुरुषस्य इति यावत्। नाम अहन्नादिपूर्वपदकस्य रात्र्यन्तस्य शब्दस्य स च रात्र्यन्तः कीदृशः? तत्पुरुषसंज्ञकः कः अच् इति भवति। पुनः तत्र अग्रे अपि उक्तं चात् संख्याव्ययादेः। नाम चात् च इति पठितं खलु सूत्रे च रात्रेः चात् तत्र संख्या गतसूत्रात् संख्याव्ययादेः इत्यस्यापि अनुवर्तनमायाति इत्यर्थः। तर्हि अहः सर्वैकदेशसङ्ख्यातपुण्यादयः तु पूर्वपदत्वेन भवन्त्येव संख्याव्ययादयः अपि पूर्वपदत्वेन प्रकृते स्वीकरिष्यन्ते। उत्तरपदं तु सर्वत्र रात्रि इत्येव भविष्यति इत्यर्थः। एवञ्च एतावत् सूत्रार्थम् उक्त्वा तस्य सरलीकरणं विधाय अग्रे कथयति व्याख्याता ननु अहरादिः रात्र्यन्तस्तत्पुरुषः नास्त्येव।
इत्यतः कश्चन विचारः अत्र आरप्स्यते, किञ्चन वार्तिकमपि अत्र आरप्स्यते। अस्य सूत्रस्य अर्थं पदच्छेदः अनुवृत्तिपूर्वकं, नाम यानि यानि पदानि प्रकृते अनुवृत्तितया आयातानि तेषाम् अनुवृत्तिपदानाम् अर्थं मनसि कृत्य वयम् एतावन्तं भागं बुद्धौ स्थापयामः। श्वः अथवा अग्रिमपाठे वयं वार्तिकं पुरस्कृत्य अस्य सूत्रस्य सर्वाणि उदाहरणानि क्रमशः चिन्तयिष्यामः। अद्य एतावदेव पठामः। सर्वेभ्यः श्रोतृभ्यः नमस्कारः। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः शुभदिनं। नमो नमः।